अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। असमयात्रायाः द्वितीये दिने प्रधानमन्त्री अद्य कालियाबोर् इत्यत्र काञ्जीरङ्गा एलिवेटेड् कॉरिडोर् इत्याख्यायाः परियोजनायाः शिलान्यासं कुर्यात्। द्वाभ्यां नूतनाभ्याम् अमृत भारत एक्सप्रेस् इत्येताभ्यां रेलयानाभ्यामपि प्रदर्शयेत् असौ हरितध्वजाम्। असमराज्यस्य अनन्तरं प्रधानमन्त्री प्राप्नुयात् पश्चिमबङ्गालराज्यं। सिङ्गूर इत्यत्र प्रायः 3,800,कोटिरूप्यकात्मिकीनां परियोजनानां कुर्यात् शुभारम्भं शिलान्यासं च। एकां जनसभाम् अपि तत्र असौ सम्बोधयेत्। ग्रीनलैंड देशमालक्ष्य ट्रम्प इत्यस्य वाणिज्यिककरयुतम् आक्रमणम्। यूरोपवर्तिषु 8 देशेषु 10% करः उद्घुष्टः। अनेन निर्णयेन नाटो इत्येतस्मिन् भवितुमर्हति विच्छेदः। भारत न्यूजीलैंड दलयोः मिथः स्पर्धात्रयसमन्वितायाः एकदिवसीय क्रीडाशृङ्खलायाः अन्तिमा निर्णायकस्पर्धा अद्य इन्दौरस्थे होल्कर क्रीडाङ्गणे भविष्यति। शृङ्खला विजेतुः निर्णयः। अत्यन्तं शैत्ये घननिहारे सत्यपि हर्षोल्लासेन आचर्यमाणं मौनी अमावस्या इत्येतत् पर्व पवित्रतीर्थेषु स्नानपुरस्सरं श्रद्धालवः कुर्वन्तः सन्ति पूजानुष्ठानादिकम्। अथ च वार्ताः विस्तृतीकृताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अद्य असमराज्ये द्वितीयं दिनमस्ति। तत्र हि प्रधानमन्त्री 9,65,00,कोटिरूप्यकसमन्वितायाः काजीरङ्गा एलिवेटेड् कॉरिडोर् इत्येतस्याः परियोजनायाः भूमिपूजनं कुर्यात्। एषा परियोजना 86 किलोमीटर परिमिता पर्यावरणानुकूला राष्ट्रियराजमार्गपरियोजना अस्ति, या हि यातायातसौविध्यम् अथ वन्यजीवनसंरक्षणं निध्याय प्रकल्पिता अस्ति। एतेन सममेव प्रधानमन्त्री गुवाहाटीतः रोहतकपर्यन्तम् अथ डिब्रूगढ़तः लखनऊ नगरं यावत् सम्बद्धाभ्याम् अमृत भारत एक्सप्रेस् रेलयानाभ्यामपि हरितध्वजं प्रदर्शयेत्। प्रधानमन्त्री नरेन्द्र मोदी अद्य पश्चिमबङ्गालराज्ये अपि अनेकासां विकासपरियोजनानां शुभारम्भं कुर्यात्। प्रधानमन्त्री हुगली जनपदस्य सिङ्गूरस्थलाय भूयोपि 3,800,कोटिरूप्यकसमन्वितानां परियोजनानाम् उपायनं प्रदद्यात्। अत्रान्तरे प्रधानमन्त्री विविध रेलपरियोजनानां शुभारम्भमपि कुर्यात्। एतासु रेलपरियोजनासु जयरामवती बरो गोपीनाथपुर मयनापुरा इत्येषा नवीना रेलपट्टिका सम्मिलिता अस्ति इति। प्रधानमन्त्री नरेन्द्र मोदी गुवाहाटी नगरे ऐषमः बागुरुम्बा दोहो इत्याख्ये उत्सवे सम्मिलितः जातः। एतस्मिन् अवसरे बोडो समुदायस्य 10,000,000 कलाकारैः सम्भूय बागुरुम्बा नृत्यं कृतम्। एतस्मिन् उत्सवे प्रधानमन्त्रीवर्यः स्वीयसम्बोधनक्रमे बागुरुम्बा दोहो इत्याख्यस्य उत्सवस्य महत्ताम् आवश्यकतां च स्पष्टीकृतवान्। बागुरुम्बा दोहो ये केवल एक उत्सव नहीं है, एक माध्यम है हमारी महान बोडो परंपरा को सम्मान देने का। ये एक माध्यम है बोडो समाज की महान विभूतियों को याद करने का। प्रधानमन्त्री नरेन्द्र मोदी पश्चिमबङ्गालराज्यस्य यात्रावधौ भारतस्य प्रथमस्य रेलयानस्य स्लीपर वन्दे भारत इत्यस्य निरीक्षणं कृतवान्। रेलयाने प्रधानमन्त्री बालैः सह संवादमपि कृतवान्। एतत् रेलयानम् आधुनिकसुविधाभिः उन्नतसुरक्षाप्रणाल्या च समन्वितमस्ति। तीव्रगतिं यात्रिसुविधाः च अवधाय एतस्य विशिष्टस्य रेलयानस्य निर्माणं कृतम्। एषा हि परियोजना भारतीय रेल विभागस्य आधुनिकीकरणे आत्मनिर्भर भारतस्य च दिशि प्रशासनस्य प्रयासान् निदर्शयति इति।
प्रधानमंत्री नरेंद्र मोदी पश्चिमबङ्गालराज्यस्य माल्दा इत्यत्र जनसभाम् एकां सम्बोधितवान्। एतस्मिन् क्रमे असौ पश्चिमबङ्गालराज्यस्य ममताप्रशासनं दयाभावरहितं संसूचितवान्। असौ उक्तवान् यत् ममताप्रशासनं निर्धनानां चिन्तां न करोति, अपि तु केवलं स्वकोशपूर्णार्थमेव कार्यं कुरुते इति। यहाँ की टीएमसी सरकार बहुत ही निर्दयी है, बहुत ही निर्मम है। केंद्र सरकार गरीबों के लिए जो पैसा भेजती है, उस पैसे को यहां टीएमसी के लोग लूट लेते हैं। टीएमसी के लोग बंगाल के मेरे गरीब भाई बहनों के दुश्मन बने हुए हैं। उन्हें आपकी तकलीफ की कोई चिंता नहीं है। वो तो अपनी तिजोरियां भरने में जुटे हुए हैं। पश्चिमबङ्गालराज्ये गहन पुनरीक्षणक्रमस्य प्रक्रियावधौ बीएलओ इत्यस्य आत्महत्यामालक्ष्य भाजपानेता सुधांशु त्रिवेदी वक्तव्यमेकं प्रकाशितवान्। असौ उक्तवान् यत् एतस्मिन् प्रकरणे राजनीतिकः हस्तक्षेपः क्रियमाणः अस्ति। असौ आरोपितवान् यत् निर्वाचनायोगस्य अथ गहन पुनरीक्षणक्रमस्य विफलताबोधनार्थम् एतादृशानि प्रकरणानि योजनापूर्वकम् उपस्थाप्यमानानि सन्ति इति। उत्तराखंड राज्यस्य स्थापनायाः 25तमे वर्षे देहरादून नगरे जागरण फोरम इत्याख्या संगोष्ठी आयोजितं गता। एतस्यां संगोष्ठ्याम् उपराष्ट्रपतिं सीपी राधाकृष्णन् इत्येतम् अथ उत्तराखंड राज्यस्य मुख्यमन्त्रिणं पुष्कर सिंह धामी इत्येतं च समेत्य अनेके गणमान्यजनाः समुपस्थिताः आसन्। उत्तराखंड राज्यं संभावनानां नूतनद्वारं, नवदिशा, नवस्वरूपं च इत्येतस्मिन् विषये जातायां चर्चायाम् उपराष्ट्रपतिवर्यः अकथयत् यत् उत्तराखंड राज्यं भारतस्य लोकतन्त्रस्य सुदृढं ध्वनिरूपमस्ति, अथ आध्यात्मिकपरम्परायाः ध्वजवाहकत्वेनापि असौ विराजते। इदं राज्यं देशसेवायाः, समर्पणस्य, देशभक्तेः च उद्धरणमस्ति। एतेन सममेव राज्यमिदं सत्यं, शिवं, सुन्दरम् इत्येतस्य उद्घोषमपि करोति इति। छत्तीसगढ़ राज्यस्य बीजापुरे सुरक्षाकर्मिभिः महती सफलता समर्जिता। कारणमिदमस्ति यत् नेशनल पार्क इत्येतस्य स्थलस्य घनयुते अरण्यक्षेत्रे नक्सल विरोध्यभियानावधौ सुरक्षाबलानां नक्सलवादिनां च मिथः जाते संघर्षे नक्सलवादिद्वयं कालकवलितम् अभवत्। तावत् संघर्षक्षेत्रात् AK-47 इत्येतम् आयुधद्वयं गृहीतमस्ति। अवधातव्यमस्ति यत् नक्सलवादिनाम् अवैधक्रियाकलापानां सूचनाप्राप्तेः अनन्तरं डिस्ट्रिक्ट रिजर्व गार्ड इति दलम् अथ STF इत्येतस्य विशेषकार्यबलस्य सैनिकाः एतस्मिन् क्षेत्रे अन्वेषणाभियानं प्रचालयन्तः आसन्। नवदिल्लीस्थिते राष्ट्रीयविज्ञानकेन्द्रे ग्रुप कैप्टन इत्युपाधिविभूषितः शुभांशु शुक्लः अत्याधुनिकायाः वर्चुअल रियलिटी अर्थात् VR थिएटर इत्येतस्याः प्रदर्शिन्याः उद्घाटनं कृतवान्। एतस्मिन् अवसरे अन्तरिक्षयात्रिणं मिलतु इत्येतस्मिन् विषये आयोजिते विशेषसत्रे असौ विद्यार्थिभिः समं प्रत्यक्षतया संवादं समाचरितवान्, अथ स्वीयम् अन्तरिक्षक्षेत्रगतम् अनुभवम् अपि विज्ञापितवान्। शुभांशु शुक्लः कथितवान् यत् आर्टिफिशियल इंटेलिजेंस अर्थात् कृत्रिमबुद्धिमत्तायाः प्रयोगः भविष्याय अतिमहत्त्वपूर्णः अस्ति। अनेन अभिभावकाः निवेदिताः यत् ते अन्तरिक्षं प्रति बालानां जिज्ञासाः वर्धापयेयुः इति। सामाजिकान्तर्जालफलकेषु बहुषु दिवसेषु एषु भ्रामकं निरूपणम् एकं बहुधा प्रसार्यमाणम् अभिलक्ष्यमाणम्। एतद्भ्रामकनिरूपणानुसारेण RBI इत्याख्यया भारतीयया अधिकोषप्रकृतिपरया हि संस्थया एतस्य नाम 26-2000 मार्च मासं यावत् ATMs इत्याख्ये स्वचालितधनाहरणयन्त्रेभ्यः 500 रूप्यकख्यापकानां मुद्रापत्राणां पिधानं विधास्यते इति। वस्तुतः भ्रामकं हि निरूपणम् एतद् अपि PIB फैक्ट चेक किंवा पत्रसूचनाभिकरणतथ्यपरीक्षणम् इत्येतेन प्रकल्पेन सर्वतः सम्प्रकाशितमस्ति।
एवं निकषे परीक्षणे सति किम् अतथ्यं किं च तथ्यम् इति सुस्पष्टं जातमस्ति। आरबीआई इत्याख्यया हि संस्थया 500 रूप्यकख्यापकानां मुद्रापत्राणां पिधानं विधास्यते इति कदापि न कथमपि च उद्घुष्टम्। एवं जनतासमक्षं तथ्यमेतत् यथापूर्वकं ख्यापितं जातमस्ति यत् 500 रूप्यकख्यापकानां मुद्रापत्राणां व्यवहरणं यथा पूर्वमेव जायेत इति। तावत् पीआईबी फैक्ट चेक किंवा पत्रसूचनाभिकरण तथ्य परीक्षणम् इत्येतेन प्रकल्पेन सततं जनाः जागरूकाः विधीयमानाः। जागरूकताकारणात् हि जनाः मिथ्यावार्तासु विश्वासं न विधाय आधिकारिकस्रोतांसि प्रति गत्वा स्वकं तथ्यं ज्ञातुं शक्ताः भवेयुः इति सबलम् एतादृशैः प्रकल्पैः सम्भाव्यते। पर्वप्रियाः भवन्ति भारतीयाः। स्थितिः कीदृशी अपि भवेत्, सनातनधर्मावलम्बिनः पर्वाचरणं सोत्साहं कुर्वन्ति। प्रमाणमेव यतः अत्यन्तं शैत्ये घननिहारे सत्यपि मौनी अमावस्या इत्येतत् पर्व हर्षोल्लासेन आचर्यमाणमस्ति। पवित्रेषु तीर्थेषु स्नानपुरस्सरं श्रद्धालवः पूजानुष्ठानादिकं कुर्वन्तः सन्ति। भारत न्यूजीलैंड दलयोः मिथः स्पर्धात्रयसमन्वितायाः एकदिवसीय क्रीडाशृङ्खलायाः अन्तिमा निर्णायिकी स्पर्धा अद्य इन्दौरनगरस्थे होल्कर क्रीडाङ्गणे भवेत्। तावत् एतस्यां स्पर्धायां शृङ्खलाविजेतुः निर्णयः अद्य भवेत्। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।